श्रीगायत्रीं त्रयीं विद्यां प्रणम्य परमेश्वरीम् अक्षमालास्तुतिं दिव्यां करोमि सुखदां सताम्। शक्तिर्या महादेवीन्दिरेश्वरीम् उमोर्ध्वकेशी ऋग्वेदा रुरूपा रुद्धिदायिनी। लुप्तधर्मास्ति लुनाम्नी अक्षरविहारिणी ऐन्द्रीह्योङ्काररूपाय चौपासनफलप्रदा। अण्डमध्यस्थिता देवी षोडशीं लोकपूज्यां तां सर्वदा संस्मराम्यहम्। ततो व्यञ्जनवर्णस्थां कमलां खगवाहनां गङ्गाञ्च धर्मदां देवीं न्यक्षरां प्रणमाम्यहम्। चण्डिकां सततं वन्दे देवीं छन्दोनुगां परां जयन्तीं क्षणनिर्घोषां निरूपा वृषवाहनाम्। टङ्कवर्णान्वितां दिव्यां ठठ शब्दनिनादिनीं डमरुभूषणां देवीं ढक्काहस्तां नमाम्यहम्। नवर्णरूपिणीं दिव्यां तप्तकाञ्चनभूषणां धावरां सततं वन्दे दण्डकारण्यवासिनीम्। धर्मशीलां नदीरूपां परब्रह्मात्मिकां तथा फलदां बहुनेत्रां च भवानीं प्रणतोऽस्म्यहम्। मालिनीतां महामायां पञ्चविंशतिवर्णिकां नत्वा पुनः स्मराम्यत्र यक्षवर्णात्मिकाद्भुताम्। यक्षिणां योग
यस्य स्मरणमात्रेण प्रसन्नां वर्णमात्रिका सम्भूयात् सा सदा लोके सर्वमङ्गलकारिणी। नेत्रद्वयखयुग्मेऽब्धे श्रीद्विजेन्द्रविनिर्मिता ज्येष्ठमासे त्रकास्यां वै प्रोद्गता साक्ष्यमालिका। इति रत्नमयीं देवीं गायत्री तुष्टिकारिणीं स्तुतिं पठेन्नरो नित्यं ब्रह्म सायुज्यमाप्नुयात्। श्रीगायत्रीं त्रयीं विद्यां प्रणम्य परमेश्वरीम् अक्षमालास्तुतिं दिव्यां करोमि सुखदां सताम्। शक्तिर्या महादेवीन्दिरेश्वरीम् उमोर्ध्वकेशी ऋग्वेदा रुरूपा रुद्धिदायिनी। लुप्तधर्मास्ति लुनाम्नी त्वेकाक्षरविहारिणी ऐन्द्रीह्योङ्काररूपाय चौपासनफलप्रदा।
शतवर्णरूपां तां स्मरामि सर्वदा शुभाम्। यस्य स्मरणमात्रेण प्रसन्नां वर्णमात्रिका सम्भूयात् सा सदा लोके सर्वमङ्गलकारिणी। नेत्रद्वयखयुग्मेऽब्धे श्रीद्विजेन्द्रविनिर्मिता ज्येष्ठमासे त्रकास्यां वै प्रोद्गता साक्ष्यमालिका। इति रत्नमयीं देवीं गायत्री तुष्टिकारिणीं स्तुतिं पठेन्नरो नित्यं ब्रह्मसायुज्यमाप्नुयात्। श्रीगायत्रीं त्रयीं विद्यां प्रणम्य परमेश्वरीम् अक्षमालास्तुतिं दिव्यां करोमि सुखदां सताम्। शक्तिर्या महादेवीन्दिरेश्वरीम् उमोर्ध्वकेशी ऋग्वेदा रुरूपा रुद्धिदायिनी। लुप्तधर्मास्ति लुनाम्नी त्वेकाक्षरविहारिणी ऐन्द्रीह्योङ्काररूपाय चौपासनफलप्रदा। अंडमध्यस्थिता देवी अकारमनुरूपिणी षोडशीं लोकपूज्यां तां सर्वदा संस्मराम्यहम्। ततो व्यञ्जनवर्णस्थां कमलां खगवाहनां गङ्गां च धर्मदां देवीं न्यक्षरां प्रणमाम्यहम्। चण्डिकां सततं वन्दे देवीं छन्दोनुगां परां जयन्तीं क्षणनिर्घोषां निरूपा वृषवाहनाम्। टङ्कवर्णान्वितां दिव्यां ठठ शब्दनिनादिनीं डमरुभूषणां देवीं ढक्काहस्तां नमामि।
पञ्चविंशतिवर्णिकां नत्वा पुनः स्मराम्यत्र यक्षवर्णात्मिकाद्भुताम्। यक्षिणां योगमायां तां रामां लक्ष्मीं सुखप्रदां वरदां शारदां दिव्यां षण्मुखीं च हरिरुद्रप्रियां देवीं क्षमाशीलां नवात्मिकां पञ्चाशद्वर्णरूपां तां स्मरामि सर्वदा शुभाम्। यस्य स्मरणमात्रेण प्रसन्नां वर्णमात्रिका सम्भूयात् सा सदा लोके सर्वमङ्गलकारिणी। नेत्रद्वयखयुग्मेऽब्धे श्रीद्विजेन्द्रविनिर्मिता ज्येष्ठमासे त्रकास्यां वै प्रोद्गता साक्ष्यमालिका। इति रत्नमयीं देवीं गायत्री तुष्टिकारिणीं स्तुतिं पठेन्नरो नित्यं ब्रह्मसायुज्यमाप्नुयात्। श्रीगायत्रीं त्रयीं विद्यां प्रणम्य परमेश्वरीम् अक्षमालास्तुतिं दिव्यां
चण्डिकां सततं वन्दे देवीं छन्दोनुगां परां जयन्तीं क्षणनिर्घोषां निरूपा वृषवाहनाम् टङ्कवर्णान्वितां दिव्यां ठठ शब्दनिनादिनीं डमरुभूषणां देवीं ढक्काहस्तां नमाम्यहम्। नवर्णरूपिणीं दिव्यां तप्तकाञ्चनभूषणां धावरां सततं वन्दे धर्मशीलां नदीरूपां परब्रह्मात्मिकां तथा फलदां बहुनेत्रां च भवानीं प्रणतोऽस्म्यहम्। मालिनीतां महामायां पञ्चविंशतिवर्णिकां नत्वा पुनः स्मराम्यत्र यक्षवर्णात्मिकाद्भुताम्। यक्षिणां योगमायां तां रामां लक्ष्मीं सुखप्रदां वरदां शारदां दिव्यां षण्मुखीं च हरिरुद्रप्रियां देवीं क्षमाशीलां नवात्मिकां पञ्चाशद्वर्णरूपां तां स्मरामि सर्वदा शुभाम्। यस्य स्मरणमात्रेण प्रसन्नां वर्णमात्रिका सम्भूयात् सा सदा लोके सर्वमङ्गलकारिणी। नेत्रद्वयखयुग्मेऽब्धे श्रीद्विजेन्द्रविनिर्मिता ज्येष्ठमासे त्रकास्यां वै प्रोद्गता साक्ष्यमालिका। इति रत्नमयीं देवीं गायत्री तुष्टिकारिणीं स्तुतिं पठे नरो नित्यं ब्रह्मसायुज्यमाप्नुयात्। श्रीगायत्रीं त्रयीं विद्यां प्रणम्य पर
तुष्टिकारिणीं स्तुतिं पठे नरो नित्यं ब्रह्म सायुज्यमाप्नुयात्। श्रीगायत्रीं त्रयीं विद्यां प्रणम्य परमेश्वरीम् अक्षमाला स्तुतिं दिव्यां करोमि सुखदां सताम्।
यक्षवर्णात्मिकाद्भुता यक्षिणां योगमायां तां रामां लक्ष्मीं सुखप्रदां वरदां शारदां दिव्यां षण्मुखीं च सरस्वती रुद्रप्रियां देवीं क्षमाशीलां नवात्मिकां पञ्चाशद्वर्णरूपां तां स्मरामि सर्वदा शुभाम् यस्य स्मरणमात्रेण प्रसन्नां वर्णमात्रिका सम्भूयात् सा सदा लोके सर्वमङ्गलकारिणी नेत्रद्वयखयुग्मेऽब्धे श्रीद्विजेन्द्रविनिर्मिता ज्येष्ठमासे त्रकास्यां वै प्रोद्गता साक्ष्यमालिका इति रत्नमयीं देवीं गायत्री तुष्टिकारिणीं स्तुतिं पठेन्नरो नित्यं ब्रह्मसायुज्यमाप्नुयात्। श्रीगायत्रीं त्रयीं विद्यां प्रणम्य परमेश्वरीम् अक्षमालास्तुतिं दिव्यां
हरिरुद्रप्रियां देवीं क्षमाशीलां नवात्मिकां पञ्चाशद्वर्णरूपां तां स्मरामि सर्वदा शुभाम्। यस्य स्मरणमात्रेण प्रसन्नां वर्णमात्रिका सम्भूयात् सा सदा लोके सर्वमङ्गलकारिणी। नेत्रद्वयखयुग्मेब्दे श्रीद्विजेन्द्रविनिर्मिता ज्येष्ठमासे त्रकास्यां वै प्रोद्गता साक्ष्यमालिका। इति रत्नमयीं देवीं गायत्री तुष्टिकारिणीं स्तुतिं पठेन्नरो नित्यं ब्रह्मसायुज्यमाप्नुयात्। श्रीगायत्रीं त्रयीं विद्यां प्रणम्य परमेश्वरीम् अक्षमालास्तुतिं दिव्यां करोमि सुखदां सताम्। शक्तिर्या महादेवीन्दिरेश्वरीम् उमोर्ध्वकेशी ऋग्वेदा रुरूपा रुद्धिदा
यस्य स्मरणमात्रेण प्रसन्नां वर्णमात्रिका सम्भूयात् सा सदा लोके सर्वमङ्गलकारिणी। नेत्रद्वयखयुग्मेऽब्धे श्रीद्विजेन्द्रविनिर्मिता ज्येष्ठमासे त्रकास्यां वै प्रोद्गता साक्ष्यमालिका। इति रत्नमयीं देवीं गायत्री तुष्टिकारिणीं स्तुतिं पठेन्नरो नित्यं ब्रह्म सायुज्यमाप्नुयात्। श्रीगायत्रीं त्रयीं विद्यां प्रणम्य परमेश्वरीम् अक्षमालास्तुतिं दिव्यां करोमि सुखदां सताम्। शक्तिर्या महादेवीन्दिरेश्वरी उमोर्ध्वकेशी ऋग्वेदा रुरूपा रुद्धिदायिनी। लुप्तधर्मास्ति लुनाम्नी त्वेकाक्षरविहारिणी ऐन्द्रीह्योङ्काररूपाय चौपासनफलप्रदा। अंडमध्यस्थिता देवी अकारमनुरूपिणी षोडशीं लोकपूज्यां तां सर्वदा संस्मराम्यहम्। ततो व्यञ्जनवर्णस्थां कमलां खगवाहनां गङ्गां च धर्मदां देवीं न्यक्षरां प्रणमाम्यहम्। चण्डिकां सततं वन्दे देवीं छन्दोनुगां परां जयन्तीं क्षणनिर्घोषां निरूपा वृषवाहनाम्। टङ्कवर्णान्वितां दिव्यां ठठ शब्दनिनादिनीं डमरुभूषणां देवीं ढक्काहस्तां नमाम्यहम्। नवर्णरूपिणीं दिव्यां तप्तकाञ्चन
नत्वा पुनः स्मराम्यत्र यक्षवर्णात्मिकाद्भुता। यक्षिणां योगमायां तां रामां लक्ष्मीं सुखप्रदां वरदां शारदां दिव्यां षण्मुखीं च सरस्वती। हरिरुद्रप्रियां देवीं क्षमाशीलां नवात्मिकां पञ्चाशद्वर्णरूपां तां स्मरामि सर्वदा शुभाम्। यस्य स्मरणमात्रेण प्रसन्नां वर्णमात्रिका सम्भूयात् सा सदा लोके सर्वमङ्गलकारिणी। नेत्रद्वयखयुग्मेऽब्धे श्रीद्विजेन्द्रविनिर्मिता ज्येष्ठमासे त्रकास्यां वै प्रोद्गता साक्ष्यमालिका। इति रत्नमयीं देवीं गायत्री तुष्टिकारिणीं स्तुतिं पठेन्नरो नित्यं ब्रह्मसायुज्यमाप्नुयात्।